హలో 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 ఓకేనా? पंतल क्या पंतल क्या लंबोदराय कलंताय विघ्न विनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं बिन्दे यङ्गामश्वमृषाणहम् अश्वपूर्वामृतमुद्यां हस्तिनारप्रबोधिनीं श्रियं देवीं उपक्वे श्रीर्मा देवी सुधां कांसोऽस्फुरां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वे श्रियं वेशारम्म రండి వాళ్ళతో సార్ రండి ఒక రెండు మాకు పర్వాలేదు తస్య ఫలాని తపసార్దంత మాయాంతరాయ రండి సార్ ఉభైర్మాందే ఉదకః కీర్తిష్టమణాదః ప్రాదుర్భూతోస్పరాష్ట్రేస్మిన్ కీర్తిమృద్ధిం దాతమే క్షిత్తవాసామలాంజాన్యవ బ్రహ్మద్విషో ఓరి पद्मप्रिय पद्मनि पद्महस्ते पद्मालय पद्मदलायदाक्षि विश्वप्रिय विष्णुमनोनुकूले तत्पाद पद्ममैथन्यसत्स्व यासा पद्मासनस्तां विपुलकृति पद्मपुत्र यदाक्षि गंभीरा वर्तनाभिस्थानाभरणमित शुभ्रवस्तोत्तरीय लक्ष्मी दासे भूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाक्षलब्धः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मश्चरद्दविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन्नो पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यारुषश्चे तस्मात् सर्वतः रुचस्सामाग्जज्ञिरे छन्दागुं जज्ञिरे तस्मादो यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयादतः गावो जज्ञिरे तस्मादो तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिदाव्यकल्पयन् मुखं किमश्यको बाहू काभूरूपादा उच्येते ब्राह्मणो मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्यद्वैश्यः पद्भ्यागं शूद्रो अजायत चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम्मकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वापि वदन् यदास्ते धाता पुरस्ताद्यमुदा जहर शक्रप्रविद्वान् प्रतिशतसहस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनेन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रीक्षते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवी स्वस्तिरस्तु किं दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तुपदे शञ्चतुष्पदे सम्राजं च
చూశాను దూరం చేస్తాను మీరు వెళ్ళండి అనంత ఆగా వస్తుంది हरि ओं शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारसहस्रपात् सभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वपादोऽस्येह भवात् पुनः ततो विश्वं विक्रामतु शासनान शनि अभि तस्माद् जायता विराजो अधिपूरुषः सजातो अच्छरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मश्चरद्दविः सप्तास्यासन् परिरयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञन्तनुवानाः तस्मादस्वा अजायन्त एकेचो भयादतः गावो गजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं विदधुः कतिदाव्यकल्पयन् मुखं किमश्यको बाहु कावूरूपादा उच्येते ब्राह्मणो शमुखमासीत् बाहुराजन्यकृतः ऊरू तदस्यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जौत्समवर्तता पद्भ्यां भूमिर्दिशस्तोत्र आतु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तं सस्तुपारे सर्वाणि रूपाणि विचिच्यधीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् परिषत्सदस्रः त्वमेवं विद्वान् अमृतैव भवति नान्यपन्था विद्यते यनाय प्रजापतिश्च गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति विरथा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणे जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वं ब्राह्मणो विद्यात् तस्य देवा असंवशे ईक्षते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छञ्जोरावृणीमहि गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति शांति शान्तिः Sukumar Writings Sukumar Writings and Bannivasu Works. Idupu Kaitam. All the best. Make 100 scores. All the best. Nalguru. Also, theatrical and
Morning, everyone, and all the best to the entire team. This is the launch. Sariri papa pada dasa sanida papa sariri papa pada dasa sanida papa dasa sa sa dasa sa sa dasa sa ri sa da ni da dasa sa sa dasa sa